महोदयम् आह्वयामि। आगत्य काञ्चन श्लोकान् श्रावयति। उद्घाटनीयं कृपया। सर्वेभ्यो नमो नमः। ओम सच्चिदानन्दरूपाय नमो अस्तु परमात्मने ज्योतिर्मय स्वरूपाय विश्वमांगल्यमूर्तये प्रकृतिः पंचभूतानि ग्रहालोका स्वरास्तथा दिशः कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम् रत्नाकराधौतपदां हिमालया किरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम् महेन्द्रो मलया सहयो देवतात्मा हिमालया ध्येयो दैवतको विन्ध्यो गिरिश्चारावलिस्तथा गङ्गा सरस्वती सिन्धुर् ब्रह्मपुत्रश्च गण्डकी कावेरी यमुना देवा कृष्णा गोदा महानदी। ओम। वाह, बहु धन्यवादः। सागरं सागरीयं नमामो वयं, काननं काननीयं नमामो वयं, पावनं पावनीयं नमामो वयं, भारतं भारतीयं नमामो वयं। यतोहि अस्मिन् एव मासे गणतन्त्रदिवसः अपि अस्ति अग्रे, अतः तादृशाः प्रस्तुतयः अपि अत्रैव सन्ति। अग्रे अहं स्वागतगीतार्थं गौरी मिश्रा भगिनीम् आह्वयामि। आगत्य स्वागतगीतं प्रस्तौति। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः गुरोर्गीवार्णभाषाया गुरोर्गीवार्णभाषाया त्वदीयं स्वागतं कुर्मः दिनं नो धन्यतं मे तत् इयं मङ्गलमयी वेला दिनं नो धन्यतं मे तत् इयं मङ्गलमयी वेला वयं यद्बालकायेते वयं यद्बालकायेते त्वदीयं स्वागतं कुर्मः दिनं वयं यद्बालकायेते त्वदीयं स्वागतं कुर्मः महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः न काचिद् भावना भक्तिः न काचित् साधना शक्तिः न काचित् भावना भक्ति न काचित् साधना शक्ति परं श्रद्धा कुसुमाञ्जलिभिः परं श्रद्धा कुसुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः परं श्रद्धा कुसुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः किमधिकं ब्रूमहे श्रीमन् निवेदन्मेतदैवैकम् किमधिकं ब्रूमहे श्रीमन् निवेदन्मेतदेवैकं न बाला विस्मृतिं नेयाः
न बाला विस्मृतिं नेया त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः गुरो गीर्वाणभाषाया त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। धन्यवादः महोदय महोदय। जयतु संस्कृतं जयतु भारतम्। धन्यवादः भगिनी, बहु उत्तमम्। अग्रे यस्य अतिथयेः वयं स्वागतगीतं कुर्मः स्म, इदानीं तस्य अतिथये वयम् एकवारं परिचयं स्वीकुर्मः। अतः अतिथिपरिचयार्थं स्वागतभाषणार्थं च अहम् अस्माकं समन्वयगणेषु महोदया राधा शर्मा इति राधा शर्मा भगिनीम् आह्वयामि अहम् अत्र आगत्य अतिथिपरिचयं स्वागतभाषणं च कारयति। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। संचालक महोदयाय कोटिशः धन्यवादः यत् मह्यं स्वागतस्य अवसरः कल्पितः। अत्र समागतेभ्यः सर्वेभ्यः नमस्कारः। प्रणतिभावैः व्याहरामः स्वागतं शुभवन्दनम्। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां सद्यस्क प्रथम द्वितीय स्तर भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणासत्रं समाचर्यते। कार्यक्रमे अस्मिन् भवतां हार्दं हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं परं सौभाग्यं वर्तते यत् संस्कृतस्य परम विदुषी डॉक्टर मनोरमा वर्याः अस्मान् प्रेरयितुं समागताः विद्यन्ते। महोदय वर्याः देहल्यां जाकिर हुसैन दिल्ली विश्वविद्यालये सहायकाचार्यायाः पदम् अलङ्कुर्वन्ति। कार्यक्रमे अस्मिन् महाभागानां वाक्पुष्पैः हार्दं हार्दं स्वागतम् अभिनन्दनं च करोमि। उत्तर प्रदेश शासनाधीनेन प्रादेशिकेन संस्कृत संस्थानेन लखनऊस्थेन भाषा विभाग संस्कृत भाषायाः व्यावहारिकताम् उन्नेतुम् अपर मुख्य सचिवः कार्यकारी अध्यक्षः जितेन्द्र कुमार वर्यः, निदेशकः विनय श्रीवास्तव वर्यः इत्यनयोः प्रेरणा मार्गदर्शने प्रशिक्षणाधिकारिणो वरिष्ठ प्रशासनिकः दिनेश कुमार वर्यश्च एतेषां मार्गदर्शने प्रशासनिक अधिकारी श्री भगवान सिंह चौहान महोदयस्य संरक्षणे समारब्धस्यास्य ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अस्याः 24-25तमे वर्षस्य नवम चक्रस्य प्रेरणासत्रे वक्तृरूपेण अस्मिन् कार्यक्रमे समुपस्थिता डॉक्टर मनोरमा महाभागाः विराजन्ते। अस्मिन् कार्यक्रमे एतेषां सर्वेषां हार्दं हार्दं स्वागतम् अभिवन्दनं च वच्मि। योजनागणे प्रशिक्षण प्रमुखानां प्रशिक्षण समन्वयकानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। तत्र संचालकेषु प्रशिक्षकाः हरिश्चन्द्रः, अमित कुमारः, गणेश दत्त द्विवेदी, ललन बाबू मौर्यः, शशिकान्तश्च एतेषां सर्वेषां प्रशिक्षक बान्धवानां अपि स्वागतं वच्मि। कार्यक्रमे अस्मिन् मंगलाचरणं, संस्थान गीतिकाम् एवं अन्य कार्यक्रमेषु भाग गृहीतवन्तः तेषामपि स्वागतं करोमि। अन्य अत्र ये सामाजिकाः सन्ति तेषाम् अपि स्वागतं वच्मि। पुनः तावत् भवतीनां च सादरम् अभिनन्दनम् अस्मिन् कार्यक्रमे वर्तते। धन्यवादः। धन्यवादः भगिनी। अग्रे अनुभवकथनाय अहं शशाङ्क महोदयम् आह्वयामि। शशाङ्क महोदय
तत् अनुभवकथनं वदति। आं महोदय, नमो नमः महोदय, सर्वेभ्यो नमो नमः। मम नाम शशांक शुभांगः। अहं पटनानगरे निवसामि। अहं व्यवसायं करोमि। संस्कृतं मम अंतःकरणे स्थिरं प्रेरणां सृजति। अस्माकं पूर्वजैरुपदिष्टं ज्ञानं संस्कृतद्वारा प्राप्तुं शक्यते। यतोहि संस्कृताध्ययनस्य सहायतेन जीवनस्य गाम्भीर्यं, शान्तिः, धैर्यं, तत्त्वज्ञानं च प्राप्तुं शक्यते। एतस्मात् कारणादेव अद्य अपि अस्माकं समाजे संस्कृतस्य शिक्षायाः आवश्यकता अस्ति। यतः संस्कृतं सर्वतत्त्वज्ञानं यच्छति। अतः अस्मिन् आधुनिके युगे अपि संस्कृत महत्वं मया अवबुध्यते। अहं संस्कृतम् अध्ययनाय प्रतिदिनं प्रेरणा अनुभवामि। नमो नमः महोदय, धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः शशाङ्क महोदयाय। अस्मिन्नेव क्रमे अनुभवकथनार्थम् अहम् इन्दुमती भगिनीम् आह्वयामि। आगत्य सा अपि अनुभवकथनं वदति। कृपया ये नमो वदति नमः महोदय। वीडियो अवश्यम् उद्घाटयन्तु। इन्दुमती महोदय नमो वीडियो। अस्तु महोदय। सर्वेषां नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। बौद्धिक सत्रस्य अध्यक्षतां करोति एतादृशः अध्यक्ष महोदयः, मुख्य अतिथि महोदयाः, समन्वयकाः, आदरणीयाः प्रशिक्षिकाः, स्नेही प्रशिक्षकः, भ्रातृभगिन्यश्च सर्वेभ्यः सादरम् अभिवादनं करोमि। अहं सर्वदा अपराधबोधम् अनुभवामि स्म यत् हिंदी माध्यमेन मम शिक्षायाः कारणात् अहं यस्मिन् भाषायाम् उच्चशिक्षां प्राप्तवती तस्मिन् भाषायां संवादं कर्तुं न शक्नोमि। अतः वर्षाणां यावत् अहं चिन्तयन् आसम् यत् अहं सम्यक् संस्कृतं वक्तुं कदापि वक्तुं शक्नोमि यत् अन्वेष्टुं प्रयतमानो अस्मि। अतीव प्रसन्नं यदा अहं 2024 वर्षस्य मई मासे उत्तरप्रदेश संस्कृत आयोजितस्य ऑनलाइन संस्कृत शिक्षण कक्षायाः विषये महोदया एवं अमित सामवेदी द्वयो द्वारा प्रथम द्वितीय स्तरीय कक्षाम् आरब्धवती। जनभाषा एवं पाणिनीय व्याकरण संस्कृत पर्यन्तं महोदयश्च यत् ज्ञानम् अहं प्राप्तवती तत् अतीव प्रशंसनीयं सराहनीयं च। महोदय सरल शब्देषु जटिल संस्कृतं पाठयित्वा अतीव सुगमं करोति। यस्मात् जनभाषा एवं पाणिनीय संस्कृत पर्यन्तं महोदयश्च यत् ज्ञानम् अहं प्राप्तवती तत् अतीव प्रशंसनीयं सराहनीयं बारं च। महोदय सरल शब्देषु जटिल संस्कृत पाठयित्वा अतीव सुगमं करोति। यस्मात् कारणात् अहं क्रमेण संस्कृते संवादं कर्तुं शक्नोमि। अमित महोदय अस्मान् सर्वान् अतीव स्नेहेन पाठयति परन्तु आवश्यकतायां ताड़यति अपि। यथा गुरु कुम्हार शिष्य कुंभ है, गही गही काढ़े खोट, नीचे हाथ सहार दे ऊपर मारे चोट। अहम उत्तर प्रदेश संस्कृत संस्थाय बहुशः धन्यवादं करोमि। यः एतादृशी शिक्षायाः व्यवस्थां कृतवान् एवं च सामवेदी महोदयाय अपि धन्यवादं ददामि यः मह्यं संस्कृत संवादं कर्तुं कौशलं ददाति। नमो नमः महोदय, धन्यवादः।
बहु धन्यवादः इन्दुमती भगिन्यै। बहु उत्तमतया कक्षायां किं किं भवति एतद् विवरणं दत्तवती। अग्रे यस्य कालस्य वयं प्रतीक्षां कुर्मः स्म, सः कालः तु आगतः एव अस्ति, किन्तु तस्मात् कालात् पूर्वम् एकं सुन्दरं गीतं श्रुत्वा वयं मनोरमा महोदयाः स्वागतं करिष्यामः। वक्तुम् अवसरः तदा महोदयायै एव भविष्यति। अतः इदानीम् एकं सुन्दरं संस्कृतगीतं शृणुमः, चलामः बसन्ती भगिन्याः समीपं। बसन्ती भगिनी। नमो नमः सर्वेभ्यः। मृदपि च चन्दनमस्मिन् देशे ग्रामः ग्रामः सिद्धवनं यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामः हरिमन्दिरमिदमखिल समीरं जनशक्ति जनसेवायै यत्र च क्रीडायै वनराजः धनुर्माता परमशिवा धनुर्माता परमशिवा नित्यं प्रातः शिवगुणगानं नित्यं प्रातः शिवगुणगानं दीपन्ति खलु शत्रुपरा यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा भाग्य विधायै निजजित कर्मा यत्र समाश्रियमर्जयति त्यागधनानां तपोनिधीनां गाथां गायति कविवाणी गाथां गायति कविवाणी गङ्गाजलमिव नित्यनिर्मलम् गङ्गाजलमिव नित्यनिर्मलं ज्ञानं सन्तति यति वाणी यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा यत्र हि नैव वसुदेव विमोह युद्धरताणां वीराणां यत्र हि कृषकः कार्यरतः सन् पश्यति जीवन साफल्यं पश्यति जीवन साफल्यं जीवन लक्ष्यं नैधनपदवी जीवन लक्ष्यं नैधनपदवी यत्र च परशिव पदसेवा यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा मृत्तिकचन्दनमस्मिन् देशे ग्रामः ग्रामः सेतवनं यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा। बहु सम्यक्, धन्यवादः। अधिकः विलम्बः मयापि न करणीयः अस्ति, अस्माभिः अपि न करणीयः, यतोहि महोदय प्रतीक्षां करोति। अहं साक्षात् डॉक्टर मनोरमां महोदयाम् आह्वयामि अत्र आगत्य अस्माकम् अग्रे कल्पितान् मार्गान् बोधयति। नमो नमः। धन्यवादः शशिकान्त महोदयः। एतावत् सुरम्यं वातावरणं प्रचलति, किन्तु मध्ये एव वातावरणस्य भिन्नता जाता। चिन्ता नास्ति। अहमिदानीं मन्त्रेण एकदा प्रारम्भं करोमि। ईशं स्मरामि। ॐ यां मेधां देवगणाः पितरश्चोपासते तया मामद्य मेधाविनं कुरु। अस्तु। उत्तर प्रदेश संस्कृत संस्थानं लखनऊ द्वारा संचालितं सद्यस्क संस्कृत भाषा शिक्षण कक्षान्तर्गतं प्रेरणा सत्रे समेषामपि स्वागतं व्याहरामि। पुनः नमो नमः। अत्र 90 जनाः सामाजिकाः युक्ताः सन्ति। प्रशंसायाः विषयोऽयं यत् स्वेच्छया अपनी इच्छा से सर्वेपि अत्र समागताः सन्ति। अतः एतेषां ये संयोजकाः सन्ति, ये प्रशिक्षकाः सन्ति, तेषां कृते इतोपि अहं धन्यवादं समर्पयामि। यतो
हि महता प्रयासेन भवन्तः महता प्रयासेन अत्र सर्वेपि सम्यक् रीत्या संस्कृतेन वदन्ति। अहं दृष्टवती अपि यदा अनुभवकथनं वदन्ति स्म जनाः, पुनः च बसन्ती महोदया सम्यक् तालं दत्त्वा गायनं कृतवती। अतः अनेन रीत्या जायते यत् इदानीं वर्तमानसमये भारतदेशः विश्वगुरुं प्रति यात्रां प्रारब्धं कृतवान्। पश्यन्तु, भारत भारत अत्र किमस्ति? भा प्लस् रतः। भा इत्युक्ते ज्ञानं, भा इत्युक्ते विद्यायां यः सर्वदा रतः भवति सः भारतदेशः। अतः इदानीं शीतर्तौ एवं तु अस्माकं सौहार्दं सुखमयम् अस्ति यत् ऑनलाइन वयं उपविष्टवन्तः। कोरोना कालस्य कृते अस्माकं हानयः अपि सन्ति, पुनः अवसरः अपि कोरोना कालतः एव समागतः। किमस्ति? भारतदेशात् पूर्वम् अन्येषु देशेषु सर्वत्र ऑनलाइन सर्वं कार्यं प्रचलति स्म। यदा कोरोना अस्माकं देशे आगतः तदनन्तरं वयमपि ऑनलाइन विषये जागरूकाः स्मः। अतः कोरोना कालानन्तरं वयं सर्वेपि ऑनलाइन प्रयोगमपि कुर्मः। अतः तदपि अस्माकं सौभाग्यमस्ति, यतोहि तत्र सर्वेपि गृहे एव पिहिता, एतदर्थं सर्वेपि ऑनलाइन क्रमेण संयुक्तः, अन्तर्जालीय माध्यमेन संयुक्तः। अतः अहं वदामि स्म भारत। अतः तत्रपि विद्यायां यः सर्वदा रतः भवति तस्मिन् देशे वयं निवासं कुर्मः, अस्माकं सौभाग्यं। पुनः च संस्कृतं पठन्ति, इतोपि वयं सौभाग्यशालिनः। और संस्कृतं सरल रीत्या पठित्वा वदामः अपि वयं, संस्कृतेन वदन्ति अपि, पुनः अस्माकं सौभाग्यम्। अहम् उदाहरणं वदामि। यथा शाखा भवन्ति, अत्र संघस्य आइडेंटिफिकेशन किमस्ति? शाखा। सर्वेपि परिचिताः एव सन्ति। संघस्य यदि परिचयं प्राप्तुं वयम् इच्छामः तदा शाखां गन्तव्यम्। अतः भारतदेशस्य अथवा संस्कृतस्य यदि परिचयम् इच्छामः तदा संस्कृते अस्माकं सम्भाषणं भवेत्। सम्भाषणमेव अस्माकं परिचयः, आइडेंटिटी अस्ति अस्माकं सम्भाषणं। यतोहि वयं भारतदेशे निवसामः और भारतः सर्वदा ज्ञाने रतः भवति, पुनः च सर्वं ज्ञानं संस्कृते एव निहितम्। अतः तत् ज्ञानं वयं कथं प्राप्तुं शक्नुमः? सम्भाषणरीत्या। इदानीं भवत्सु एव बहवः सन्ति ये श्लोकोच्चारणं कुर्वन्ति, पुनः च पठन्ति लिखन्ति अपि। इदानीमेव यः परह्यः एका न्यूज़ आगतमस्ति DD न्यूज़ मध्ये, यत् संस्कृतश्लोकश्रवणमात्रेणैव अस्माकं माइग्रेन् यद् भवति, मस्तिष्के यद् शिरोवेदना अस्ति तद् दूरी गच्छति। अतः संस्कृत श्लोकं भवन्तः सर्वेपि पठने, वदने, श्रवणे च समर्थाः सन्ति। पुनः अस्माकं जीवनस्य यद् उद्देश्यमस्ति, आनन्दं, शान्तिः, तद् उद्देश्यपूर्तिं भवन्तः एव कुर्वन्ति। कथं? यतोहि आनन्दं कदा प्राप्नोति? पश्यन्तु, अस्माकं जीवने यद् वयं कार्यं कुर्मः, पाठनं कुर्मः, पठनं वा, गृहकार्याणि कुर्मः अथवा विद्यालयस्य कार्याणि, शॉपिंग कुर्मः अथवा गृहकार्याणि, यत्किमपि वयं कार्यं कुर्मः, तेन कार्येण किञ्चित् कालं यावत् वयं सुखिनः भवामः। किन्तु अस्माकं तद् खुशी, अस्माकं तद् आनन्दं सर्वदा पर्यन्तं दीर्घकालं यावत् तिष्ठेत्, तत्कृते वयं किं कुर्मः? संस्कृतं पठामः। यतोहि क्षम्यतां, स्यूतकं तत्र अस्ति।
आनन्दं स्वीकर्तुं वयं संस्कृतं पठामः। कथं? यथा इदानीम् एषः अमित महोदयः मां सूचितवान् यत् इदानीं 12 जनवरी मासे युवदिवसरूपेण सर्वेपि आचरन्ति, यतोहि स्वामी विवेकानन्द जयन्ती पर्वणः आसीत्। पुनः तत्र कनेक्षन् कथमस्ति संस्कृतस्य? स्वामी विवेकानन्दः तस्य सम्पूर्णं जीवनं संस्कृतमयमेव अस्ति। सः देशे विदेशे वा यत्किमपि कार्यं कृतवान् तत्मूलं वेदान्तं, तद्मूलम् अध्यात्मम्। यदि वयं कुत्रचिदपि किमपि कार्यं कुर्मः, यदि अस्माकं कनेक्षन् अध्यात्मविषये अस्ति, वयं जानीमः यत् कार्यानन्तरम् असफलता प्राप्ता, तर्हि वयं नैराश्यं न अनुभवामः, यतोहि वयं जानीमः यत् कर्मणि एव अधिकारः। पुनः यावत् शक्यं तावदेव अहं करोमि, फलं मम हस्ते नास्ति। अनेन सुभाषितेन भगवद्गीतायाः सुवचनेन वयं शान्तिं प्राप्नुमः। किन्तु ये संस्कृतं न पठन्ति, ये सुभाषितं न जानन्ति, ये भगवद्गीतायाः सारं न जानन्ति, ते दुःखम् अनुभवन्ति। पुनः ते आत्महत्यामपि कुर्वन्ति। संपूर्ण ब्रह्मांडे यदि आत्महत्या ये कृतवन्ति हिस्ट्री इतिहासं यदि पश्यामः चेत् तेषु एकमपि नास्ति यः संस्कृतं पठित्वा आत्महत्यावान् नास्ति। कथं? यत् सुभाषितं जानाति, सः सर्वदा जानाति यत् मम कर्मः केवलं मयि एव अधिकारः। अतः एव येषां पृष्ठभूमि संस्कृतेन युक्ता अस्ति, येषां जीवने संस्कृतम् अस्ति, ते सर्वत्रैव प्रसिद्धन्ति। इदानीं सम्पूर्ण भारतदेशे ये पदस्थाः सन्ति तत्र पश्यन्तु, पश्यन्तु, प्रतिदिनं 3 उत्थाय वयं विवेकानन्दविषये स्म। स्वामी विवेकानंद जी उपनिषद सर्वेषां अध्ययनं कृतवान्, गीता अध्ययनं कृतवान्, साहित्यविषये अनेक स्वामी विवेकानंद से जीवे योग सर्वं संस्कृतं पठित्वा अन्ते व्याकरणस्य लघुसिद्धान्तकौमुदीं अन्यान् पाठान् अपि कदाचित् वयं तकनीकी व्यवस्थाद्वारा इति सर्वं शृण्वन्तः स्म, अतः तकनीकी समस्या कारणात् किञ्चित् विच्छेदः जायमानः अस्ति। तावत् अहं पङ्कज महोदयम् आह्वयामि। पङ्कज महोदय आगत्य एकं मधुरं च सुन्दरं गीतं गायति। अस्ति वा? नास्ति। आं महोदय। योशिका शृङ्गी भगिनी आगच्छति। तावत् एकं महोदय द्वारा मधुरं गीतं शृणुमः।
भुवन भूषण भव्य भारत वर्षभूति निधान है। जय जया जय धृत विनय नय, जय जया जय धृत विनय नय। हृदय हिंदुस्तान है, अनवद्य हिंदुस्तान है। यत्र रत्नवसुंधरा, यत्र मणिमय भूधरा। अमृतवाहिन्यस्तटिन्नयस्तव समृद्धि वितान है। हृदय हिंदुस्तान है, अनवद्य हिंदुस्तान है। वेद मर्यादा धर्म सत्य धर्म सनातनम, दिव्य पावन जीवनम तव विहित शास्त्र विधान है। हृदय हिंदुस्तान है, अनवद्य हिंदुस्तान है। विश्वव्यापिन्यायतिः लोकमंगल संस्कृतिः। जय जयार्यावर्त हिंदू जनोघमंडितमान है। हृदय हिंदुस्तान है, अनवद्य हाँ हाँ हिंदुस्तान योषिका है। भगिनी विरमम्। हाँ धन्यवादः भगिनी। तावत् भगिनी नासीत् अतः एतत् सुरम्यं क्षम्यतां गीतं शृणुमः इष्मः। पुनः स्वागतम्। ओम भगिनी। क्षम्यताम क्षम्यताम मम अस्ति ना ऑनलाइन हमारे हाथ में नहीं है, कब क्या हो जाए कुछ नहीं कहा जा सकता है। क्षम्यताम। उक्तम् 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 अहं सर्वम् उक्तवान् अस्मि अस्मिन् सन्निधौ। आम, चिंता नास्ति। तो हम चर्चा कर रहे थे कि अस्माकं देशे ये उच्च पदस्थाः सन्ति, शीर्षस्थाः सन्ति, तेषामपि सर्वेषां जीवने संस्कृतम् अस्ति। संस्कृतम् इत्युक्ते सम प्लस कृतं, सम्यक्तया यः कार्यं करोति सः संस्कृतयुक्तः। पश्यन्तु, अस्माकं जीवने यत् किमपि वयं कुर्मः तद् यदि सम्यक्तया कुर्मः तदेव संस्कृतम्। इदानीं यथा अहम् उदाहरणरूपेण वदामि, अस्माकं मुख्यम् उद्देश्यं किमस्ति? आनन्दार्थम्। अस्माकं जीवनस्य उद्देश्यम् आनन्दः, आनन्देन वयं जीवामः। तर्हि आनन्दम् इदानीम् अनुभवामः यत् संस्कृतेन विना नास्ति। संस्कृतेन इत्युक्ते केवलं सम्भाषणेन न, किन्तु संस्कृते यद् निहितं ज्ञानं, यदि तद् ज्ञानम् अस्माकं व्यवहारे अस्ति तद् वयम् आनन्दिताः। यथा सुभाषितम्, अस्माकं मुख्यं किमस्ति? सम्भाषणम्। सम्भाषणम् इत्युक्ते सुभाषितम्। मोदी महोदयः वदति, यदि प्रत्येकस्य जीवने एकमेव सुभाषितं भवेत् तस्य जीवन परिवर्तनं भवति। अतः यदि सुभाषितं सुन्दरवचनं, श्लोकमस्ति, प्रियवाक्य प्रदानेन सर्वे तुष्यन्ति जन्तवः। प्रेम की भाषा सब समझते हैं। तो जब हमको पता है ये सर्वे तुष्यन्ति जन्तवः केन? प्रियवाक्य प्रदानेन। अतः वचने का दरिद्रता। जब भी यदा वयं वदामः प्रियवाक्यं वदामः, अस्माकं व्यवहारः संस्कृतमयम् अस्ति, अतः वयं सर्वदा प्रियं वदामः। पुनः यथा इदानीं सर्वेपि इतः शिक्षणं प्राप्तवन्तः। पुनः किमस्ति? सर्वेपि जानन्ति यत् सर्वकारीयपक्षतः सर्वेषु विद्यालयेषु तथा संस्कृतमयं वातावरणं नास्ति यथा आङ्ग्लभाषायाः अस्ति। अतः संस्कृते अस्माकं सेवाभावः भवेत्, अस्माकं समर्पणम् अपि भवेत्। समर्पणस्य कृते यथा भवन्तः पूर्वमेव उक्तवन्तः, संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। अतः किमस्ति? वयं सर्वेपि अवगतवन्तः यत् संस्कृतस्य सम्भाषणानन्तरं संस्कृतसेवाकार्यं
वयं कथं कर्तुं शक्नुमः, यतोहि सर्वेपि अत्र सामाजिकाः जनाः सन्ति। समाजे यत् परिवर्तनं भवति तत् परिवर्तनं संपूर्ण शासने अपि भवति। अतः संगठने कलियुगौ संगठने शक्तिः अस्ति। यदि वयं, यतोहि अत्र पश्यामि अहं 90 जनाः युक्ताः, 90 जनाः 10 दिवसेषु 15 दिवसेषु वा यदि संस्कृतं पठन्ति, यदि सर्वत्र वयं प्रेरयामः अथवा एकमेकं सुभाषितं पाठयामः अथवा स्वकीये गृहे एव संस्कृतमयं वातावरणं कुर्मः, तेन अन्येषु हस्ते अपि संस्कृतं गमिष्यति, अस्माकं यद् उद्देश्यमासीत् आनन्दम् आगमिष्यति। तर्हि स्वामी विवेकानंद जीवनः अस्माकं कृते सर्वेषां कृते प्रेरकः अस्ति। पुनः इदानीं यत् अस्माकं भारते, यतोहि भा प्लस् रतः, विद्यायां सर्वदा वयं रतः भवामः। अस्मिन् एव सनातन परम्परां द्रष्टुं पश्यन्तु, 12 वर्षानन्तरं प्रयागराजे संगमे महाकुम्भः दृश्यते। तत्र किमस्ति, यदि अस्माकं देशे, अस्माकं भारते कण कण में, रग रग में, प्रत्येकेषु मनुष्येषु रग रग में, कण कण में, रक्त में उसके संस्कृत है। यदि उस रक्त में उस संस्कृत, और फिर देखिए हमारी कितनी बड़ी विशाल परंपरा है कि 500 साल अंग्रेजों के अधीन रहे हम, उसके बाद मुगलों के हम अधीन रहे, उसके पश्चात भी यदि आज हम महाकुंभ में प्रथम दिवस 1.5 करोड़ लोग स्नान कर रहे हैं, तो क्या वो संस्कृत का प्रभाव नहीं है? वो मात्र संस्कृतस्य एव प्रभावः दृश्यते। हमने अपनी परंपरा को कैसे कैसे बचा के रखा है, ये मात्र हुआ है संस्कृत की वजह से। जिस समय वायुयान नहीं थे, रेल यान नहीं थे, मेट्रो नहीं थी, ट्रेन नहीं थी, कार नहीं थी, उस समय आदि गुरु शंकराचार्य ने संपूर्ण देशे भ्रमणं कृत्वा कृत्वा संस्कृतस्य प्रचारः प्रसारः सः कृतवान्। इदानीम् अस्माकं हस्ते अस्ति यत् वयं कथं संस्कृतस्य संरक्षणं संवर्धनं च कुर्मः। अतः इतः वयं संकल्पितः भवामः यत् इदानीं संस्कृत संभाषणानन्तरं संस्कृतेन एव वयं श्लोकोच्चारणं सुभाषितं पठामः च, पुनः अन्यान् प्रेरयामः च। सम्यक्। अतः संकल्पेन विना न किमपि भवितुं शक्यते। अतः यथा अहम् उक्तवती यत् सेवा हि परमो धर्मः, संस्कृत विषये संस्कृतस्य कृते मम का भूमिका इति कृपया सर्वेपि विचारं करिष्यन्ति, यतोहि सर्वेपि इच्छन्ति यत् कार्यं करणीयं, किन्तु कार्यं कथं करिष्यामः। एवं एकम् अस्माकं चमुकृष्ण शास्त्री महोदयः आसीत्, सः वदति स्म, यदि वयं वदामः यत् कार्यं करणीयं, तदा सः वदति करोतु। कथं कुर्मः? तदा सः चिन्तयति स्म, चिन्तयतु चिन्तयतु, स्फुरति स्फुरति, चिन्तनेन एव स्फुरति, मतलब नूतन प्रयोगः आगच्छन्ति। सम्यक्। अतः इदानीं समयः द्रुतमानः अस्ति, गतिमानः अस्ति। मध्ये अहं मम कर्तनमपि अभवत्। इदानीम् अहं स्वकीयां वाणीं विरमामि। एकः पृच्छति भा प्लस् रतः, अहं न सम्यक्तया द्रष्टुं शक्नोमि यत् तस्य अर्थः किमस्ति। भादीप्तौ अस्माकं धातुः अस्ति, भादीप्तौ। दीप्तौ इत्युक्ते यः सर्वदा प्रकाशितः भवति, यथा सूर्यः प्रकाशते, सर्वदा प्रकाशं ददाति, अतएव भादीप्तौ। अतः प्रकाशमानः सदा कः भवति? यः विद्वान् भवति, यः ज्ञानी भवति, यः विद्यां पठति, सः प्रकाशितः भवति सर्वदा स्वकीयेन ज्ञानेन। रतः इत्युक्ते यः सर्वदा तस्मिन् कार्ये रतः भवति, संयुक्तः भवति, निरन्तर्येण तस्य अभ्यासं करोति, तदस्ति रतः। अतः भा प्लस रतः, जो अपने ज्ञान में हमेशा लगा रहता है और अपने ज्ञान में लगे रहने के पश्चात जो सबको प्रकाशित करता है, ऐसा हम भारत देश में निवास कर रहे हैं। इसीलिए वो विश्वगुरु था, विश्वगुरु ही हमेशा रहेगा। और अस्माकं ये एतेषाम् अस्माकं सर्वेषामपि सौभाग्यम् अस्ति यत् इदानीं सम्पूर्ण भारतवर्षे संस्कृतस्य कृते सर्वेषामपि अनुरागः दृश्यते। अतः मम का भूमिका इति विषये वयं संकल्पं कुर्मः।
इदानीं सर्वेषां पुनः धन्यवादं कृत्वा अहं विरमामि। धन्यवादः। नमो नमः। महोदयायै बहुशः धन्यवादः अस्मान् बोधितवती। इदानीं यथा अस्माकं कक्षायाः क्रमशः प्रस्तुतयः आसन् ताः प्रस्तुतयः तु समाप्ताः। अन्तिमे वयं धन्यवादज्ञापनार्थं गणेश्वर द्विवेदी महोदयम् आह्वयामः। आगत्य महोदयः धन्यवादज्ञापनं करोति। आम्, मम ध्वनिः आयाति वा? आगच्छति प्रिय। अस्तु, धन्यवादाः। तर्हि मदीयं सौभाग्यम् अस्ति यत् अस्माकं तत्र महोदयेन आभारं वक्तुम् अहम् आदिष्टो। अतः महोदयानां कृते कोटिशः धन्यवादाः। वस्तुतः अस्माकं सौभाग्यम् अस्ति यत् अस्माकं मध्ये डॉक्टर मनोरमा महोदया उपस्थिताः। मनोरमा महोदयायाः वचनानि श्रुत्वा वयं सर्वेपि प्रसन्नाः। महोदया उक्तवती यत् भारतम् इत्यस्य विषये विद्यायां सर्वदा रताः तादृशाः भारतः वयं सर्वेपि तत्र निवसामः। इतोपि महोदय विवेकानन्दमहोदयस्य कृते उक्तवती यत् विवेकानन्दमहोदयस्य सम्पूर्णजीवनं संस्कृतमय आसीत्। तो अहं चिन्तयामि महोदयानां जीवनम् अपि संस्कृतमय एव अस्ति। नगरे नगरे प्रवहति दिशि दिशि पावन संस्कृतधाता। एतादृशैः विचारैः सम्पूर्णं जीवनं समर्पति महोदयाः सदा सर्वदा संस्कृत उत्थानाय संलग्ना भवति। महोदयानां वचनानि श्रुत्वा वयं सर्वेपि प्रेरिताः अभिषिञ्चिताः। यथा महोदया उक्तवती कि संस्कृत संभाषणम् एव अस्माकं परिचयमस्ति। वयं तत्र महोदयायाः पाठ्यं प्राप्य वयम् अग्रे गच्छामः। महोदयाभ्यः कोटिशः धन्यवादाः। महोदयानां कृते कोटिशः धन्यवादान् वितनोमि। अस्मिन्नेव क्रमे संस्थानस्य निर्देशकमहोदयेभ्यः धन्यवादान् वितनोमि। येषां निर्देशने संस्कृत ऑनलाइन संभाषणकक्षाः गृहे गृहे संस्कृतम् इत्यादयः योजनाः अनवरत प्रचलन्त्यः सन्ति। निर्देशकमहोदयानां कृते अपि कोटिशः धन्यवादाः। अत्र उपस्थिताः समन्वयगणेषु तत्र श्रीमन्तः धीरज मैठाणी महोदयेभ्यः, दिव्यरंजन महोदयेभ्यः, सुश्री राधा शर्मा महोदयाभ्यः अपि धन्यवादान् वितनोमि। एतेषां महोदयानाम् अथक प्रयासेन एव तत्र एतादृशाः संस्कृतकक्षाः पावनगङ्गारूपेण प्रवहति। महोदयाः सर्वदा संलग्नाः भवन्ति संस्कृतकार्यक्रमेषु। अतः पुनः एकवारं महोदयानां कृते कोटिशः धन्यवादाः। अत्र उपस्थिताः ये अस्माकं प्रशिक्षकाः सन्ति येषां साहाय्येन एतादृशानि बौद्धिकसत्राणि सर्वदा भवन्ति। तेषु श्रीमन्तः शशिकान्त महोदयेभ्यः, अमित महोदयेभ्यः, लल्लन बाबू